वास्यसि प्रतिगं श्रीमन्महागणाधिपति नमो रुद्रपदयो सम्भावाय शरत्सद्गुरु साईनाथदेवताय नमः। हरिमयग्रन्थाय धीमहि वक्रकुण्डाय धीमहि तन्नो ददगणाधीशवक्तानं सर्वलोकलज्जमयोपाधिगतुभ्यं वास्यसि प्रतिगं श्रीमन्महागणाधिपति नमः। सद्गुरु साईनाथदेवताय नमो नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वर गुरु साक्षात् परब्रह्मा तस्मै श्री गुरुवे। सद्गुरु साईनाथ देवताय श्री गुरु दत्तात्रेय स्वामी देवताय श्री आंजनेय स्वामी देवता श्री रामचरणाभ्यो नमस्कारं समर्पयामि। श्री साईनाथ देवता अष्टकम। ओम साईनाथाय नमः। ओम साई लक्ष्मीनारायणाय नमः। ओम साई कृष्ण शिव मारुतिरूपाय नमः। ओम साई सैसुदाय नमः। ओम साई गोदावरी तटश्रीवासी नमः। ओम साई भक्तरदाय नमः। ओम साई सर्वहराय नमः। ओम साई भूतवासाय नमः। ओम साई भूतभविष्यभावचिताय नमः। ओम साई कालत्याय नमः। ओम साई कालकालाय नमः। ओम साई कालकालाय नमः। ओम साई कालत्राय नमः। ओम साई प्रत्याय नमः। ओम साई प्रतिभेदाय नमः। ओम साई जीवद्राय नमः। ओम साई सर्वद्राय नमः। ओम साई भक्तवानस्मदाय नमः। ओम साई भक्तवान प्रतिनाय नमः। ओम साई अन्नवस्त्रदाय नमः। ओम साई आरोग्यशमदाय नमः। ओम साई धनमप्रदाय नमः। ओम साई बुद्धिसिद्धिदाय नमः। ओम साई पुत्रगतिकमाधवी नमः। ओम साई योगश्यहाय नमः। ओम साई आपद्बान्धवी नमः। ओम साई मार्गवंदे नमः। ओम साई नित्यस्वर्गदाय नमः। ओम साई प्रियाय नमः। ओम साई प्रीतिप्रदाय नमः। ओम साई मंत्रानंदाय नमः। ओम साई सच्चिदानंदाय नमः। ओम साई नित्यानंदाय नमः। ओम साई परमेश्वराय नमः। ओम साई परमेश्वराय नमः। ओम साई परब्रह्मणे नमः। ओम साई परमात्मने नमः। ओम साई ज्ञानशुक्रे नमः। ओम साई जगदपित्रे नमः। ओम साई भक्तानां मातृधातृपिताय नमः। ओम साई भक्ततिलाय नमः। ओम साई शरणगदाय नमः। ओम साई शक्तिभक्तिदाय नमः। ओम साई ज्ञानदाय नमः। ओम साई प्रभुदाय नमः। ओम साई सत्साई पापरिशेखराय नमः। ओम साई हृदगदाय नमः। ओम साई कामेश्वराय नमः। ओम साई सिद्धस्थिताय नमः। ओम साई गुणस्थिताय नमः। ओम साई अनंतगुणाय नमः। ओम साई प्रत्यदाय नमः। ओम साई जयाय नमः। ओम साई दृढाय नमः। ओम साई अपरचित्ताय नमः। ओम साई त्रिलोकते नमः। ओम साई सर्वोदय नमः। ओम साई सर्वसुंदराय नमः। ओम साई सर्वोच्चाय नमः। ओम साई बहुरूपविष्णुते नमः। ओम साई अच्युताय नमः। ओम साई उस्माय नमः। ओम साई मनोहृदाय नमः। ओम साई प्रमोदाय नमः। ओम साई सर्वदुर्लभाय नमः। ओम साई साहसाय नमः। ओम साई अनंत धीमानवी नमः। ओम साई पुण्यशरणागतदाय नमः। ओम साई तीर्थाय नमः। ओम साई वासुदेवाय नमः। ओम साई सत्यनारायण नमः। ओम साई लोकनाथाय नमः। ओम साई पापनाथाय नमः। ओम साई प्रतिदेवासदाय नमः। ओम साई ब्रह्मचर्यदाय नमः। ओम साई सिद्धेश्वराय नमः। ओम साई सिद्धसंकल्पाय नमः। ओम साई योगेश्वराय नमः। ओम साई भगवते नमः। ओम साई भक्तवत्सलाय नमः। ओम साई पुरुषोत्तमाय नमः। ओम साई सत्यवत्य कामक्रोधाय नमः। ओम श्री कामशिनाय नमः। ओम साई दक्षिणामूर्ति नमः।